शरीरं सुरूपं तथा वा कळत्रं यशश्चारुचित्रं धनं मेरुतुल्यं गुरोरङ्घ्रिपद्मे मनश्चेन्न लग्नं तदः किं तदः किं तदः किं तदः किं कळत्रं धनं पुत्रपौत्रादि सर्वं गृहं बान्धवा सर्वमेतद्धि जातं गुरोरङ्घ्रिपद्मे मनश्चेन्न लग्नं तदः किं तदः किं तदः किं तदः किं षडङ्गादिवेदो मुखे शास्त्रविद्या कवित्वादिगद्यं सुपद्यं करोति गुरोरङ्घ्रिपद्मे मनश्चेन्न लग्नं तदः किं तदः किं तदः किं तदः किं विदेशेषु मान्यस्वदेशेषु धन्य सदाचारवृत्तेषु मत्तेन चान्य गुरोरङ्घ्रिपद्मे मनश्चेन्न लग्नं तदः किं तदः किं तदः किं तदः किं क्षमामण्डले भूपभूपालवृन्दै सदा सेवितं यस्य पादारविन्दं गुरोरङ्घ्रिपद्मे मनश्चेन्न लग्नं तदः किं तदः किं तदः किं तदः किं यशो मे गदं दिक्षु दानप्रतापा जगद्वस्तु सर्वं करे यत्प्रसादात् गुरोरङ्घ्रिपद्मे मनश्चेन्न लग्नं तदः किं तदः किं तदः किं तदः किं न भोगेन योगेन वा वाजिराजौ न कान्तासुखेनैव वित्तेषु चित्तं गुरोरङ्घ्रिपद्मे मनश्चेन्न लग्नं तदः किं तदः किं तदः किं तदः किम् अरण्येन वा स्वस्य गेहेन कार्ये न देहे मनोवर्तते मे त्वनर्घ्ये गुरोरङ्घ्रिपद्मे मनश्चेन्न लग्नं तदः किं तदः किं तदः किं तदः किम् गुरोरष्टकं यः पठेत् पुण्यदेही यतिर्भूपतिर्ब्रह्मचारी च गेही लभेद्वाञ्छितार्थपदं ब्रह्मसंज्ञं गुरोरुक्तवाक्ये मनो यस्य लग्नम्।